ये कर्म का ब्रह्म आप है, बोल दीजिएगा। अस्मिन् कर्मणि तम मे ब्रह्म भवः। ये जो ऊपर वाला है, ऊपर का सीढ़ी। ॐ मह ब्रह्मादिगणं प्रथमं पुलस्तादेति मतसरुचो when आवह सुबुद्न्यपमाभिष्टा सतस्यो निमततस्य विवह। एक ब्रह्मणे नमः। फूल अक्षत बीच वाला में। ओम मह विष्णु भगवान को ओम नमस्ते। ओम मह इदम जल छिड़क दीजिए और फूल अक्षत लग दीजिए। ओम इदम विष्णुर्विचक्रमे त्रेधा निदधे पदम मा समूढस्य पागुं सुरेश्वाहा। ओम विष्णवे नमः। नीचे वाला में। हरि ओम नमस्ते रुद्रमन्यभूतातैकवे नमः बाहुभ्यं मतते नमः। ओम ब्रह्मा विष्णु प्रजापतये नमः। आवं स्थापयामि, पूजयामि, नमस्करोमि। सुप्रसन्नो भव सर्वदा। यथा लब्धो मृतुपचारे पूजयामि, नमस्करोमि। प्रणिता प्रोक्षण्यपात्रे नमः स्थापयामि। घृत पात्र के सामने थोड़ा अक्षत छोड़ दीजिए। ये नहीं पानी इसमें समय लग जाए। हरि ओम मह ॐ अग्नि प्रज्वलितं वन्दे जातवेदं हुताशनं सुवर्णावह्निममलं समृद्धि सर्वतोमुखं स्वाहा। शक्तियुताय शान्तिकर्मणि आधार धारणं न अग्नये नमः। उसमें अक्षत का छींटा कर दीजिए तो अग्नि भगवान को। हरि ओम मह ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रो देवता आदित्यो देवता विश्वे देव देव इन्द्रो देवता वरुणो देवता। ॐ मह अग्नये नमः। यथा लब्धो मृदुपचारे पूजयामि, नमस्करोमि। अरे, अगरबत्ती एक पैकेट गुजराई दिले हो। कपूर आहे, हाँ। फिर हाथ में अक्षत लीजिए। कपूर डाल दीजिए। और वहाँ में छिड़कते जाइएगा। ओम मह ओम रत्न मंदिराय नमः। ओम चतुर्द्वार मंडलाय नमः। ओम रत्न वेदिकाय नमः। ओम श्वेतसत्राय नमः। ओम ऐश्वर्याय नमः। ओम अघर्माय नमः। ओम अज्ञानाय नमः। ओम वैराग्याय नमः। ओम ऐश्वर्याय नमः। ओम भूर्भुवस्सुः दारुण नाम्ना अग्नये नमः। सुप्रसन्नो भव सर्वदा। यथा लब्धो मृतपचारे पूजयामि, नमस्करोमि। वो जो उधर में कलशा रखे हैं ना, वहाँ में जल छिड़क दीजिए। पूरब, पूरब में जल छिड़क दीजिए। भाभी जी, वो थाल लेके आप वहीं सामने जाइए। थाल लेके सामने जाइए आप। वहाँ से धूप का दिया सामने। वो कलशा को जल छिड़क दीजिए ऋग वेद भगवान को। जल छिड़के, वो अक्षत लेके हाथ जोड़े, नमस्कार करें। जला के। हरि ओम महा ओम अग्निमेढे पुरोहितं जगस्य देवामृत्तिजं होतारं रत्नधातारमम्मः। ॐ पूर्वे ऋग्वेदाय नमः। ऋग्वेदां स्थापयामि, पूजयामि, नमस्करोमि। प्रेम से बोले ऋग्वेद भगवान के। ऋग्वेदां स्थापयामि, पूजयामि, नमस्करोमि। सुप्रसन्नो भव सर्वदा। इसमें जल छिड़क दीजिए यजुर्वेद को ध्यान करके। ओम यजुर्वेदाय नमः। जल छिड़क दिए, फूल अक्षत लेके हाथ जोड़े। हरि ओम महा ओम इखेतोर्जेत्वा वस्तु देवो वः सविता प्राक्रयतु श्रेष्ठा तमाय कर्मण आप्यायतमग्ना इन्द्राय भागं प्रजापतिरनमिव ऐष्णामावस्तेन ईशतमा घसगुंसो ध्रुवा अस्मिन् गोपतो स्वा तव हिर्जजमानस्य पशुन् पाहि। ओम भूर्भुवस्सुः शुक्ल यजुर्वेदाय नमः। वो कलशा के ऊपर में। ओम शुक्ल यजुर्वेदाय नमः। इसमें आइए। हाँ, फूल अक्षत लेके हाथ जोड़ देंगे सामवेद को। हरि ओम। ओम अग्ना आया हिवेतये गृणानो हव्यदातये निहुतासुस्सिः वर्गे ओम सामवेदाय नमः। सामवेदा आवं स्थापयामि पूजयामि। ओम अथर्ववेदाय नमः। ओम सन्नो देवीरभिष्टिय आपो भवन्तु पितये संजो रवि स्रवन्तु नः। ओम अथर्ववेदाय नमः। सुप्रसन्नो भव सर्वदा यथा लब्धो मिलितपचारे पूजयामि नमस्करोमि अनन्तकोटि नमस्कारान् समर्पयामि नमस्करोमि। रख दीजिए। ओम अथर्ववेदाय नमः। सुप्रसन्नो भव सर्वदा यथा लब्धो मितपचारे पूजयामि नमस्करोमि। ओम रत्नवेदिकाय नमः। रत्नवेदिकाय नमः। सुप्रसन्नो भव सर्वदा। छेड़ दीजिए। आद्यस्थलिपात्रे और नवग्रह लकड़ी क्या है? थोड़ा हाथ में जल लीजिए। हाथ में जल लीजिए थोड़ा दाहिना हाथ में। हरि ओम ओम हरि ओम ओम प्रजापतयेति प्रजा जल लीजिए। हरि ओम ओम इंद्रायति प्रजापति ऋषि त्रितुप छंदः इंद्र देवता होमे। दाहिने हाथ में रखिए जल को बेटे जी, आप दाहिने हाथ में दीजिए। ओम प्रजापतयति प्रजापति ऋषि त्रितुप छंदः प्रजापति देवता होमे विनियोगः। पंडित जी इधर ये तो घी डाल दीजिए। पंडित जी है इधर आइए। ब्रह्मा जी चलिए घी डाल दीजिए। ओम इधर आइए। होगा ये महिला सब थोड़ा बोला। ओम प्रजापतये स्वाहा। फिर दाहिने हाथ में जल लीजिए जजमान। ओम इंद्रायति प्रजापति ऋषि त्रिषु छंदः इंद्र देवता आज्य होमे विनियोगः। जल को यहाँ आगे छोड़ दीजिए। ओम इंद्राय स्वाहा। घी डाल दीजिए। इदम इंद्राय नमः। प्रणीत प्रोक्षण्य पात्रे क्षिपेत्। फिर जल लीजिए दाहिने हाथ में। ओम अग्नायति प्रजापति ऋषि त्रिषु छंदः अग्निदेवता आज्य होमे विनियोगः। छोड़ दीजिए। ओम अग्नये स्वाहा। इदम अग्नये नमः। प्रणीत पात्रे क्षिपेतः। फिर जल लीजिए। ओम सोमायति प्रजापति ऋषि त्रिषु छंदः सोमदेवता आज्य होमे विनियोगः। छोड़ दीजिए। ओम सोमाय स्वाहा। इदम सोमाय नमः। फिर जल लीजिए। ओम भूर्भुवः स्वः महाव्याहृतीनां प्रजापति ऋषि अग्नि वायु सूर्य देवता अग्निधाने विनियोगः। छोड़ दीजिए। ओम भू स्वाहा। इदम अग्नये नमः। ओम भुवः स्वाहा। इदम वायवे नमः। स्वाहा स्वाहा। इदम सूर्याय नमः। डिश लेना, डिश डिश। मुरारे शिखरन्धकारे भानो शशि भूमि सुतो बुधस्स गुरुश्च शुक्रः शनिराहुकेतु सर्वे ग्रहाः शान्तकरा भवन्तु। श्री सूर्यादि नवदेवताभ्यो स्वाहा। थोड़ा सा डलवा दे, थोड़ा सा डलवा दे। सब लोग खड़ा हो गया। मुख्य यजमान को करवा आप लोग। ॐ गणानां गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमातुमजासि गर्भधम्। ॐ गणपतये स्वाहा। इदं गणपतये नमः। अम्बेऽम्बिकें बालिके नमानैति कसन ससतसकः सुभद्रिकां काम्पिलवासिनीं। ॐ गौरी स्वाहा। इदं गौरी नमः। ब्रह्माजगनं प्रथमं पुलसा द्विषीमतसरुचो वेन आवह सुपुज्ञापमा विष्टा सतश्चयो निमततस्य विवाह। ॐ ब्रह्मणे स्वाहा। ॐ इदं विष्णु विचक्रमे त्रेधा निदधे पदं वा समूढैः पाकुं सुरे स्वाहा। ॐ विष्णवे नमः। नमस्ते रुद्रमन्यवौ तदैकवे नमः बाहुभ्यं मुतते नमः। ॐ रुद्राय स्वाहा। इदं रुद्राय नमः। ॐ हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे स्वाहा। ॐ हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे स्वाहा। ॐ हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे स्वाहा। ॐ हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे स्वाहा। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे स्वाहा। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे स्वाहा।